श्रीरामचारित्रमञ्जरी श्रीमान् विष्णुः प्रजातो दशरथनृपते रामनाथोतनीतो विश्वामित्रेण मन्त्राहृदनुजसहितस्ताटकघातुकोस्त्रं ब्राह्माद्यं प्राप्य हत्वा निशिचरनिकरं यज्ञपालो विमोच्याहल्यां शापाच्च भङ्क्त्वा शिवधनुरुपयन् जानकीं प्रसीदेत्। आयन् राम सभायोर्ध्वनि निजसहजैर्भर्गवेश्वा सरोषाद्धत्वा सुरारिं पुरगौतनुतस्तापसैर्भूपपृष्टैः कल्याणानन्तधर्मो गुणलवरहितः प्राणिनामन्तरात्मे चाद्युक्तश्चाभिषेके पुरजनमहितो मह्यतां मे वचोऽपि। कैकेयी प्रीतिहेतोः स सहजनृपजो वल्कलीयानरण्यं गङ्गातारी गुहार्चः कृतरुचिरजटो गीष्पतेः पुत्रमान्यः तीर्त्वा कृष्णां प्रयातोऽवतु निजममलं चित्रकूटं प्रपन्नं स्वाम्बाविर्भातरं तं श्रुतजनकगतिः सान्त्वयन् लिप्ततीर्थः दत्त्वास्मै पादुके स्वे क्षितिपर्णकृतौ प्रेष्यतं काकनेत्रं वेश्याराज्योत्तृणाम्नो वनमतसमितो दण्डकं तापसेष्टं कुर्वन् हत्वा विराधं खलकुलदमनं याचितस्तपसाग्रैस्तेषां दत्त्वा भयं श्वानशिदनुरिषूधीन् यानगस्तात्यात् स पायात्। आसीनः पञ्चवट्यामकुरुत विकृतां राक्षसीं यो द्विसप्तक्रव्यादानप्यनेकानत करमवदीति दूषणं च त्रिशीर्षं मारीचं मार्गरूपं दशवदनवृतामाकृतिं भूमिजां याम् अन्विष्यन्नार्तगृद्रं स्वगतिमतनयन् मामवेद्घ्नन् कबन्धम् पम्पातीरं स गच्छन्निह कृतवसतिर्भक्तितुष्टः शबर्यै दत्त्वा मुक्तिं प्रकुर्वन् हनुमत उदितं प्राप्तसुग्रीवसख्यः सप्तच्चित्वा सारान् विधिवरबलिनो वालिभित्सूर्यसूनुं कुर्वाणो राज्यपालं समवतु निवसन् मौल्यवत्कन्दरेशौ नीत्वा मासान् कपीशानिह दशहरितः प्रेक्ष्य सीतां विचित्यायात श्रीमद्धनुमद्गीरमत समनुसृत्य गच्छन् कपीन्द्रैः सुग्रीवाद्यैरसङ्ख्यैर्दशमुखसहजं मानयन्नप्तिवाच दैत्यज्ञः सेतुकारी रिपुपुररुदवेद्वा नैर्वैरिकाति भग्नं कृत्वा दशाश्चं गुरुतरवपुषं कुम्भकर्णं निहत्य प्रद्यस्त्वा शेषनागं पदकमलनतं तार्क्षमानन्दरामः सर्वानुज्जीवयन्तं गिरितरमनगश्चाञ्जनेयं कपीन् स्वान् विज्ञानास्त्रेण रक्षन् समयतु दमयं लक्ष्मणाच्चक्रशत्रून् क्रव्यादान् घ्नसङ्ख्यानपि दशवदनं ब्रह्मपूर्वैः सुरेशैः पुष्पैराकीर्यमाणो कुतवः विमलमाप्य सीतां विधाय रक्षोनाथं सभक्तं स्वपुरमतः गतः पुष्पकस्तः समस्तैः साम्राज्ये चाभिषिक्तो निजजनमखिलं मानयन्मे गतिः स्यात् रक्षन् क्षोणिं समृद्धां नुत मुनिर्भीमानयन् वायुसूनुं प्रेषादित्यात्मजादीन् व्यतनुत भरतं यौ राज्येऽनुमान्य कार्ये सौमित्रिमार्तस्व गदितकृतरिघ्नोत शत्रुघ्नो यो हत्वासौ दुष्टशूद्रं विजयसुतगुभवेत् कुम्भजान्मालभारी यज्ञं तन्वन् त्रिकोटिर्व्यतुदत भरताद्यैः सुरानीश्यवाक्याद्यास्यन् दामात्रीपुरं भुजिमतस नयन्नात्रसून् स्वराज्ये कृत्वा श्री ह्री हनुमद् कृतविमलचरच्चामरच्छत्र शोभि ब्रह्माद्यैः स्तूयमानो निजपुरविरसत्पादपद्मोऽवतान्मान्। इति श्रीरामचरित्रमञ्जरी लेशतः कृता राघवेन्द्रेण यतिना भूयाद्रामप्रसादतः। इति श्रीमत्सुधीन्द्रकरकमलसञ्जात राघवेन्द्र इति कृता श्रीरामचारित्रमञ्जरी सम्पूर्णा।